औषधे चिन्तये विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियं सङ्गमे दुःस्वप्ने स्मरं गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैवं सर्वकार्येषु माधवम्। षोडशेतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापा विनिर्मुक्तो विष्णुलोके महीयते।